आवाम वयम अहम वयम अहम आवाम वयम माम माम आवाम अस्मान माम आवाम अस्मान त्वम युवाम यूयम वदन्तु त्वम त्वम यम यूयम युवाम यूयम त्वाम त्वाम यूयम युवाम यूयम त्वाम युवाम युष्मान यूयम द्वितीया विभक्ति युवाम ना युवाम युवाम युष्मान सम्यक् समीचीनम् तर्हि वयं द्वितीया विभक्तिं पठितवन्तः ज्ञातवन्तः खलु द्वितीया विभक्तिं पूर्णां द्वितीया विभक्तिं वयं पठितवन्तः ज्ञातवन्तश्च अद्य वयं द्वितीया विभक्ति सम्बद्धम् एकं पाठं पठामः अद्य वयं द्वितीया विभक्ति सम्बद्धम् एकं पाठं पठामः खलु अस्तु अस्माकम् इदानीम् अत्र ये वर्गान् कुर्वन्ति ते प्रायः सर्वे केचन गृहस्थाः सन्ति केचन महाविद्यालये पठन्ति केचन विश्वविद्यालये पठन्ति खलु अस्माकं वर्गे ये सन्ति अथवा याः सन्ति ताः सर्वेपि इदानीं काश्चन किं कुर्वन्ति इदानीं गृहस्थाः सन्ति काश्चन इदानीं महाविद्यालये पठन्ति काश्चन विश्वविद्यालये पठन्ति काश्चन उद्योगं कुर्वन्ति खलु उद्योगं नाम वृत्ति চাকরি জব তাহলে আমাদের এই ক্লাসে যারা আছেন সকলের কেউ কেউ এখন গৃহস্থ আছেন কেউ মহাবিদ্যালয়ে পড়ছেন কেউ বিশ্ববিদ্যালয়ে পড়ছেন অথবা কেউ চাকরি করছেন তাই তো এবং খলু इदानीम् आगत्य वयं पूर्वं कुत्र पठितवन्तः इतः नाम महाविद्यालये आगमनात् पूर्वं वयं सर्वे विद्यालये पठितवन्तः खलु विद्यालये पठितवन्तः भवन्तः भवत्यः स्वीयं विद्यालयं स्मरन्ति वा विद्यालयम् इदानीं भवत्यः इदानीं स्वीयं विद्यालयं स्मरन्ति वा নিজেদের বিদ্যালয়কে স্মরণ করেন তো এখনো विद्यालये यापितानि यानि दिनानि बहु सम्यक् आसन् खलु इदानीं वयं तस्य विद्यालयस्य स्मरणं कुर्मः मध्ये मध्ये न वा अद्य वयं तस्यैव विद्यालयस्य किञ्चित् सम्बद्धम् एकं पाठं पठामः भवन्तः स्क्रीन् पश्यन्ति वा दृश्यते प्रदर्शनी दृश्यते सम्यक् अस्माकं पाठः अद्य कः अस्ति अस्माकं विद्यालयः कः पाठः अस्माकं विद्यालयः अस्माकं विद्यालयः अस्माकं विद्यालयः इति अस्ति पाठस्य शीर्षकं कस्य शीर्षकं
अस्माकं विद्यालयः अस्माकं विद्यालयः न, अस्माकं विद्यालय इति शीर्षकम अस्माकं पाठस्य शीर्षकम शीर्षकम नाम হচ্ছে হেডিং ঠিক আছে এটা হচ্ছে আমাদের আজকে যে পাঠ করব সেই পাঠের হেডিং আছে কি अस्माकं विद्यालयः अस्माकं विद्यालय इति अद्य अस्माकं पाठस्य शीर्षकम् अस्ति शीर्षके पदद्वयमस्ति कति पदानि सन्ति पदद्वयम् अस्ति कति पदानि सन्ति पदद्वयम् पदद्वयम् अस्ति अस्माकम् इति एकं पदं विद्यालयः इति अपरं पदं खलु अस्माकम् इत्यत्र षष्ठी विभक्तिरस्ति का विभक्तिरस्ति षष्ठी विभक्ति अस्ति विभक्तिरस्ति अस्य अर्थं केवलं भवन्तः जानन्तु अस्माकं नाम आमादेर विद्यालयः विद्यालयः रामः नरः अश्वः वृद्धः शब्दान् स्मरन्ति वा आं महोदय रूपाणि विद्या अश्वः अश्वौ अश्वाः नरः नरः युवकः युवकौ युवकाः युवकाः विद्यालयः विद्यालयौ विद्यालयाः अस्तु अस्माकम् अद्य पाठः अस्ति अस्माकं विद्यालयः पाठ्यबिन्दुः कः अस्ति पाठ्यबिन्दु नाम का अस्ति द्वितीया विभक्तिः पाठ्यबिन्दु नाम अस्मिन् पाठे कस्याः विभक्तेः कस्य प्रयोगः अधिकः अस्ति अस्माकम् अस्मिन् पाठे द्वितीया विभक्तेः प्रयोगः अधिकः अस्ति कस्याः विभक्तेः प्रयोगः अधिकः अस्ति द्वितीया विभक्तिः द्वितीया न द्वितीया द्वितीया वदतु द्वितीया विभक्तिः द्वितीया विभक्तेः प्रयोगः अधिकः अस्ति तर्हि अद्य वयं विद्यालयविषये एकं पाठं पठामः एषः पूर्वम् अहं केवलं पठामि भवन्तः ध्यानेन शृण्वन्तु पश्यन्तु एषः अस्माकं विद्यालयः विशालः अस्ति अत्र 500 छात्राः पठन्ति विद्यालयस्य भवनं सुन्दरं विद्यालयः पर्वतस्य उपरि अस्ति विद्यालयस्य वामतः उद्यानम् अस्ति दक्षिणतः अपि उद्यानम् अस्ति विद्यालयस्य पुरतः ध्वजस्तम्भः अस्ति विद्यालयस्य पृष्ठतः वृक्षाः सन्ति जयश्री भगिनी एकवारम् इमां पङ्क्तिं पठतु एषः अस्माकं विद्यालयः विद्यालयः अस्माकं विद्यालये विशालः अस्ति अत्र 500 छात्राः पठन्ति विद्यालयस्य पठन्ति दीर्घः नास्ति खलु पठन्ति विद्यालयस्य भवनं विद्यालयस्य भवनं सुन्दरं विद्यालय पर्वतस्य उपरि अस्ति उपरि इति अस्ति वा उपरि अस्ति अथवा उपरि उपरि अस्ति वा उपरि अस्ति
विद्यालयस्य वामतः विद्या पुनः वदति विद्या विद्यालयस्य वामतः उद्यानम् अस्ति दक्षिणतः अपि उद्यानम् अस्ति विद्यालयस्य पुरतः ध्वजस्तम्भः पुरतः अस्ति वा पुरतः अस्ति उत पुरतः इति अस्ति पुरतः ध्वजस्तम्भः अस्ति ध्वजस्तम्भः नास्ति ध्वजस्तम्भः अस्ति स्तम्भः नास्ति भ इति अस्ति ध्वजस्तम्भः अस्ति विद्यालयस्य पृष्ठतः वृक्षाः सन्ति पृष्ठतः वृक्षाः सन्ति सम्यक् सुन्दरं पठितम् एषा अस्माकम् अध्यापिका रमा एषा अस्मान् संस्कृतं पाठयति सा कथां श्रावयति क्रीति जातं न भविष्यति सा कथां श्रावयति पाठ्योपकरणानि दर्शयति सुभाषितानि वाचयति गीतानि अपि गायति सम्भाषणमपि बोधयति अस्माकं गणिताध्यापकः उत्तमतया गणितं बोधयति सः उत्तरकथनार्थम् अस्मान् प्रेरयति विनोदकणिकाः उक्त्वा सर्वान् हासयति अंकिता भगिनी अंकिता भगिनी शृणोति भवती पठतु एषा अस्माकं अध्यापिका रमा अध्यापिका यत्र दीर्घः अस्ति तत्र दीर्घम् उच्चारणं करोतु एषा अस्मान् संस्कृतं पाठयति सा कथां श्रावयति पाठ्योपकरणानि दर्शयति सुभाषितानि वाचयति गीतानि अपि गायति सम्भाषणम् अपि बोधयति अस्माकं गणिताध्यापकः अस्माकं गणिताध्यापकः उत्तमतया गणितं बोधयति गणितं नास्ति गणितं गो इति अस्ति वा ओकारः अस्ति वा गणितं बोधयति सः उत्तरकथनार्थम् अस्मान् प्रेरयति विनोदकणिका उक्त्वा सर्वान् हासयति विनोदकणिकाः उक्त्वा सर्वान् हासयति वयं विद्यालयारम्भसमये प्रार्थनाश्लोकान् वदामः ततः प्रमुखवार्ताः शृणुमः अनन्तरं स्वकक्षां गच्छामः सायं 5:00 वयं पाठान् पठामः मध्याह्ने भोजनविरामसमये पाथेयं स्वीकुर्मः सायं वयं क्रीडामः क्रीडा आनन्दं ददाति
शक्तिमपि ददाति अनुशासनं बोधयति परस्परमैत्रीं वर्धयति गृहे वयं पाठान् पठामः प्रश्नानाम् उत्तराणि लिखामः श्लोकान् कण्ठस्थीकुर्मः ततः स्वज्ञानं वर्धयामः वयम् उत्तमाः छात्राः भविष्यामः। दीपान्विता भगिनी भवती पठतु। आं महोदय। हम्म, वयं हम्म, विद्यालयारम्भसमये हम्म, प्रार्थना श्लोकान् वदामः हम्म, ततः हम्म। प्रमुखवार्ताः शृणुमः अनन्तरं शृणु नु इति दीर्घः स्वकक्षा नास्ति खलु शृणुमः। आं महोदय। हम्म, अच्छा न अस्तु। अस्तु। हम्म, हम्म, अनन्तरं हम्म, स्वकक्षां गच्छामः हम्म, सायं 5 वादनपर्यन्तं वयं हम्म, पाठान् हम्म। पठामः अस्तु मध्याह्ने इदानीं श्रेया भगिनी पठतु। श्रेया भगिनी भवती। मध्याह्ने भोजनविरामसमये हम्म, पाथेयं हम्म, स्वीकुर्मः सायं वयं हम्म, क्रीडामः क्रीडा आनन्दं ददाति शक्तिमपि ददाति अनुशासनं अस्तु इदानीं बोधयति देविका भगिनी भवती पठतु। परस्परमैत्री वर्धयति गृहे वयं हम्म, पाठान् पठामः प्रश्नानाम् हम्म, उत्तराणि लिखामः श्लोकान् हम्म, कण्ठस्थीकुर्मः ततः स्वज्ञानं वर्धयामः वयम् उत्तमाः छात्राः भविष्यामः। सम्यक् शोभनम्। उत्तमं पठितवन्तः भवन्तः। क्षम्यताम् अद्य सर्वाः भवत्यः सन्ति। भवान् कोऽपि नास्ति अद्य। सम्यक्। अयं पाठः किमर्थं यदा भवताम् उच्चारणशैली सम्यक् स्यात् तदर्थम् अयं पाठः नाम वाचनम्। एतत् किमासीत्? वाचनम् खलु। अहम् एकवारं पठितवान् ततः अनन्तरं भवन्तः अपि अनुपठितवन्तः खलु। मम शब्दं शृण्वन्ति? महोदय। अस्तु तर्हि अहम् इदानीं परस्परम् अर्थान् ज्ञास्यामः वयम् इदानीं। एकैकं वाक्यं पठामः तस्य अर्थं ज्ञातुं चेष्टां कुर्मः। एषः अस्माकं विद्यालयः। एषः कः? विद्यालयः। एषः कः? अस्माकं विद्यालयः। एषः कः? अस्माकं एषः विद्यालयः। पूर्णवाक्येन उत्तरं प्रदेयम्। एषः कः? एषः अस्माकं विद्यालयः। एषः केषां विद्यालयः? एषः अस्माकं विद्यालयः। एषः अस्माकं विद्यालयः। अस्माकं विद्यालयः विशालः अस्ति। अस्माकं विद्यालयः विशालः अस्ति। अस्माकं विद्यालयः कीदृशः अस्ति? अस्माकं विद्यालयः विशालः अस्ति। विशालः अस्ति। विशालः नाम बृहद् अस्ति। विशालः नाम बृहद् अस्ति।
अस्माकं कः विशालः अस्ति? अस्माकं अस्मान् विद्यालयः विद्यालयः विशालः अस्ति। अत्र 500 छात्राः पठन्ति। अत्र 500 छात्राः पठन्ति। के पठन्ति? 500 छात्राः 500 छात्राः पठन्ति। केवलं वदतु, के पठन्ति? छात्राः पठन्ति। के पठन्ति? छात्राः पठन्ति कति छात्राः पठन्ति? 500 छात्राः पठन्ति। 500 छात्राः कुत्र पठन्ति? अस्माकं विद्यालये 500 छात्राः पठन्ति। अत्र মানে কি? এইখানে, এখানে, এখানে বলতে আমাদের বিদ্যালয়ে, তাই তো? তর্हि अत्र 500 छात्राः कुत्र पठन्ति? अस्माकं विद्यालये 500 नाम गति? 500 नाम 500 50 নয়, 50 মানে হচ্ছে 50, ঠিক আছে? 500 শতম মানে কি? 100, 100 আগে পঞ্চ আছে, 500 মানে 500, ঠিক আছে? 50 মানে হচ্ছে 50। विद्यालयस्य भवनं सुन्दरं। विद्यालयस्य भवनं कीदृशम्? विद्यालयस्य भवनं सुन्दरं। विद्यालयस्य भवनं सुन्दरं। कस्य भवनं सुन्दरं? विद्यालयस्य भवनं सुन्दरं विद्यालयस्य भवनं सुन्दरं। विद्यालयः पर्वतस्य उपरि अस्ति। पर्वतस्य विद्यालयः कुत्र अस्ति? विद्यालयः पर्वतस्य उपरि अस्ति पर्वतस्य उपरि कः अस्ति? विद्यालयः अस्ति। पर्वतस्य उपरि विद्यालयः अस्ति। विद्यालयस्य वामतः उद्यानमस्ति। विद्यालयस्य उपरि पर्वतः अस्ति, क्षम्यतां, पर्वतस्य उपरि विद्यालयः अस्ति। विद्यालयस्य वामतः उद्यानमस्ति। विद्यालयस्य वामतः किमस्ति? विद्यालयस्य वामतः उद्यानम् अस्ति। विद्यालयस्य उद्यानं कुत्र अस्ति? विद्यालयस्य वामतः अस्ति वामतः नाम प्राथमिकस्तरे भवन्तः पठितवन्तः खलु? वाम दिके कृष्णप्रिया भगिनी पाठितवती खलु? तर्हि विद्यालयस्य वामतः उद्यानमस्ति। दक्षिणतः अपि उद्यानमस्ति। दक्षिणतः किमस्ति? दक्षिणतः उद्यानमस्ति। कस्य दक्षिणतः अपि उद्यानमस्ति? विद्यालयस्य उद्यानमस्ति। विद्यालयस्य दक्षिणतः अपि उद्यानमस्ति। विद्यालयस्य पुरतः ध्वजस्तम्भः अस्ति। विद्यालयस्य पुरतः कः अस्ति? विद्यालयस्य पुरतः ध्वजस्तम्भः अस्ति ध्वजस्तम्भः अस्ति। ध्वजस्तम्भः कुत्र अस्ति? विद्यालयस्य पुरतः अस्ति। ध्वजस्तम्भः विद्यालयस्य पुरतः अस्ति।
विद्यालयस्य पृष्ठतः वृक्षाः सन्ति। विद्यालयस्य पृष्ठतः के सन्ति? विद्यालयस्य पृष्ठतः वृक्षाः सन्ति। विद्यालयस्य पृष्ठतः वृक्षाः सन्ति। वृक्षाः कुत्र सन्ति? विद्यालयस्य पृष्ठतः वृक्षाः सन्ति। विद्यालयस्य पृष्ठतः वृक्षाः सन्ति। अस्मिन् पाठे कुत्रापि सन्देहः अस्ति? प्रथमपङ्क्तौ सन्देहः अस्ति वा? सन्देहः नास्ति। अर्थम् अवगतवत्यः भवत्यः? अस्तु महोदय। नाम नूतनः शब्दः अस्ति वा यस्य अर्थं न जानन्ति? अर्थं न जानन्ति एवं कश्चन नूतनः शब्दः अस्ति वा? नास्ति खलु? सर्वे अत्र विद्यमानानां सर्वेषां शब्दानाम् अर्थान् जानन्ति खलु? এখানে যতগুলো শব্দ আছে সবগুলোর অর্থ তোমরা জানো, তাই তো? তো एषा अस्माकम् अध्यापिका रमा। अत्र काचित् विद्यालये काचित् अध्यापिका अस्ति। छात्रः तत्र अध्यापिकायाः पार्श्वे गतवान्, तत्र अध्यापिकान् दर्शयित्वा वदति एषा अस्माकम् अध्यापिका रमा। एषा का? एषा अस्माकम् अध्यापिका रमा। रमा एषा अस्मान् संस्कृतं पाठयति। एषा अस्मान् संस्कृतं पाठयति। किं पाठयति? पाठयति, संस्कृतं पाठयति। किं पाठयति? संस्कृतं पाठयति। कान् संस्कृतं पाठयति? अस्मान् संस्कृतं पाठयति। तर्हि पश्यन्तु अत्र द्वितीया विभक्तिरस्ति न वा? किं पाठयति? संस्कृतं पाठयति। कान् संस्कृतं पाठयति? अस्मान् संस्कृतं पाठयति। का अस्मान् संस्कृतं पाठयति? का एषा अस्मान् संस्कृतं पाठयति। का अस्मान् संस्कृतं पाठयति? अध्यापिका रमा अस्मान् संस्कृतं पाठयति। अध्यापिका एषा नाम अध्यापिका रमा। एषा रमा अथवा एषा अध्यापिका रमा अस्मान् संस्कृतं पाठयति। सा कथां श्रावयति। कां श्रावयति? कथां श्रावयति। कथां श्रावयति। कां श्रावयति? कथां श्रावयति। का कथां श्रावयति? अध्यापिका रमा कथां श्रावयति। अध्यापिका रमा, सा अध्यापिका रमा कथां श्रावयति। पाठ्योपकरणानि दर्शयति। पाठ्योपकरणानि दर्शयति। कानि दर्शयति? पाठ्योपकरणानि दर्शयति। सुभाषितानि वाचयति। कानि वाचयति? सुभाषितानि वाचयति। गीतानि अपि गायति। कानि अपि गायति? गीतानि अपि गायति। सम्भाषणमपि बोधयति। कानि अपि बोधयति? क्षम्यतां, किमपि बोधयति। सम्भाषणमपि बोधयति। अस्माकं
गणिताध्यापकः उत्तमतया गणितं बोधयति। किं बोधयति? गणित गणितं बोधयति। गणितं बोधयति। कः गणितं बोधयति? अस्माकं गणिताध्यापकः बोधयति। गणितं बोधयति। अस्माकं गणिताध्यापकः कथं गणितं बोधयति? अस्माकं उत्तमतया गणितं गणिताध्यापकः बोधयति। उत्तमतया गणितं बोधयति। तया गणितं सः उत्तरकथनार्थम् अस्मान् प्रेरयति। कान् प्रेरयति? उत्तरकथनार्थं कथनार्थम् अस्मान् कान् प्रेरयति। प्रेरयति? अस्मान् प्रेरयति। कान् प्रेरयति? अस्मान् प्रेरयति। अस्मान् प्रेरयति। कः अस्मान् प्रेरयति? गणिताध्यापकः अस्मान् गणिताध्यापकः सः गणिताध्यापकः अस्मान् प्रेरयति। सः गणिताध्यापकः अस्मान् कथं प्रेरयति? सः गणिताध्यापकः उत्तरकथनार्थं प्रेरयति। विनोदकणिकाः उक्त्वा सर्वान् हासयति। कान् हासयति? विनोद सर्वान् हासयति। सर्वान् हासयति। काः उक्त्वा सर्वान् हासयति? विनोदकणिकाः उक्त्वा सर्वान् हासयति। सर्वान् हासयति। विनोदकणिकाः उक्त्वा सर्वान् हासयति। अत्र कुत्रापि नूतनः शब्दः आगतः वा अस्मिन् पाठे? उत्तरकथनार्थं মানে উত্তর বলবার জন্য উত্তর বলার জন্য। विनोदकणिकाः विनोदकणिकाः नाम जोक्स जोक्स जोक्स। পাঠ্য উপকরণানি নাম পড়ার যে সমস্ত উপকরণ হয়, ডাস্টার, তোমাদের চক ইত্যাদি দিয়ে যখন সংস্কৃত পড়াই আমরা, তখন আমরা বিভিন্ন বিষয় দেখিয়ে বলি কি না, এষः চষকः, এষः চামসः, এতৎ দর্পণম, বলি তো আমরা বিষয় দেখিয়ে দেখিয়ে আমরা উপস্থাপন করি। সেরকম যখন ক্লাসে, যখন প্রাইমারি লেভেলের ক্লাস হয়, তখন তারা বিভিন্ন জিনিস দেখিয়ে দেখিয়ে পরিচয় করায় কিনা ছেলেদেরকে। ওটা হচ্ছে পাঠ্য উপকরণ, পড়ার যে সমস্ত উপকরণ সেই সমস্ত জিনিসগুলো দেখান। अन्यत्र कुत्रापि सन्देहः अस्ति वा? नास्ति। अस्तु, सम्यक् अस्ति खलु? पाठनं रोचते खलु? आं महोदय, रुचिकरम् अस्ति? आं महोदय। भवन्तः बोरिङ्ग् भवन्ति वा? न अस्ति महोदय। बोरिङ्ग् न भवन्ति खलु? यदि भवन्ति तर्हि मां वदन्तु। न महोदय। अहमपि मध्ये मध्ये विनोदगणिकां श्रावयामि। आम्। तर्हि भवन्तः यदि इच्छन्ति तर्हि अहमपि मध्ये मध्ये विनोदगणिकां श्रावयिष्यामि। अतः भवन्तः बोरिङ्ग् मा भवन्तु। एकस्य शिक्षकस्य पार्श्वे एकः छात्रः पठति स्म। ग्रामेषु भवति खलु गृहशिक्षकाः, प्रति गृहं गत्वा गृहं गत्वा पाठयन्ति खलु? शृण्वन्ति वा? मम शब्दं शृण्वन्ति? श्रूयते। अहम् एकं विनोदगणिकां श्रावयामि। एकस्मिन् ग्रामे एकः गृहशिक्षकः आसीत्। कः आसीत्? गृहशिक्षकः गृहशिक्षकः आसीत्। सः गृहशिक्षकः
গৃহশিক্ষক মানে হোম টিচার হয়, যেগুলো হয় না বাড়িতে বাড়িতে গিয়ে পড়ায়, বুঝতে পেরেছো? तो एकस्मिन् ग्रामे एकः गृहशिक्षकः आसीत्। सः एकं छात्रं पाठयितुं तस्य गृहं गच्छति स्म। एकदा सः शिक्षकः तं छात्रं पाठयितुम् आगतवान्। सः छात्रः धूर्तः आसीत्, अतीव चञ्चलः आसीत्। तस्य कदापि पाठे मनः न लगति स्म, तस्य पाठे कदापि मनः न भवति स्म, अतीव चञ्चलः आसीत्। सः शिक्षकः आगतवान्, सः शिक्षकं वदति, महोदय अद्य पाठनात् पूर्वम् अहम् एकां कवितां श्रावयामि, अहं भवन्तम् एकां कवितां श्रावयामि। बालकः वदति, अहम् एकां कवितां श्रावयति। शिक्षकः वदति, अस्तु। गृहशिक्षकः किं चिन्तयति, अस्तु धनं ददाति, अस्तु ममपि चलति, अहम् आगच्छामि, पाठयामि, गच्छामि, किमस्ति। सः छात्रः वदति, महोदय अहम् एकां कवितां श्रावयामि। शिक्षकः वदति, अस्तु श्रावयतु। तदानीं सः छात्रः वदति, चषकः चषकः, तदुपरि चषकः, तदुपरि चषकः, तदुपरि चषकचतुष्टयं, तदुपरि चषकपञ्चकं, तदुपरि चषकः, तदुपरि चषकः। तदानीं शिक्षकः क्रुद्धः अस्ति, अरे भोः, भवान् उक्तवान् कवितां श्रावयिष्यति, परन्तु अस्यां कवितायां किमपि नास्ति खलु, केवलं चषकः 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 इति। तदानीं सः छात्रः वदति, महोदय मम कथायाः भावः तथा नास्ति। सः शिक्षकः वदति, कथायाः भावः कः अस्ति? महोदय भवान् अत्र बैलेन्स् पश्यतु, एतावन्तः चषकाः सन्ति, परन्तु एकोऽपि चषकः न पतति। अवगतवन्तः गणिकाम्? हरि ओम, মহোদয়। বুঝতে পারলে না? হ্যাঁ, বুঝতে পেরেছো? आम आम महोदय। सम्यक् अस्ति? अवगच्छामि। सम्यक् अस्ति। সে বলছে, স্যার আপনি শুধু গ্লাস গ্লাস গ্লাসই দেখছেন, হ্যাঁ, আপনি আমার এখানে ব্যালেন্সটা দেখুন, ব্যালেন্স। এতগুলো গ্লাস আছে কিন্তু একটা গ্লাস আমার কিন্তু পড়ছে না। तर्हि भवन्तः विनोदगणिकाम् अवगतवन्तः। वयम् इदानीं पाठं पठामः। वयं विद्यालयारम्भसमये प्रार्थनाश्लोकान् वदामः। कान् वदामः? प्रार्थनाश्लोकान् वदामः। प्रार्थनाश्लोकान् वदामः। वयं कदा प्रार्थनाश्लोकान् वदामः? वयं विद्यालयारम्भसमये प्रार्थनाश्लोकान् वदामः। ततः प्रमुखवार्ताः शृणुमः। काः शृणुमः? प्रमुखवार्ताः शृणुमः। अनन्तरं स्वकक्षां गच्छामः। अनन्तरं कुत्र गच्छामः? अनन्तरं स्वकक्षां गच्छामः। सायं 5:00 वयं पाठान् पठामः। वयं कान् पठामः? वयं पाठान् पठामः। वयं पाठान् पठामः। वयं कदा पाठान् पठामः? सायं 5:00 पाठान्
पठामः मध्याह्ने भोजनविरामसमये पाथेयं स्वीकुर्मः। किं स्वीकुर्मः? पाथेयं पाथेयं स्वीकुर्मः। पाथेयं कदा स्वीकुर्मः? भोजनविरामसमये मध्याह्ने भोजनविरामसमये। मम सकाशे नूतनं भवति। पाथेयं पाथेयम् एतत् शब्दस्य मम सकाशे नूतनं भवति। पाथ्यमस्य अर्थः न टिफिन्। टिफिन् अस्तु। टिफिन् टिफिन् पाथेयं स्वल्पाहारं यदा भवति भोजनादिकं किमपि पाथेयं। सायं वयं क्रीडामः। वयं किं कुर्मः? वयं क्रीडामः। वयं कदा क्रीडामः? सायं वयं क्रीडामः। क्रीडा आनन्दं ददाति। किं ददाति? आनन्द्यं ददाति। आनन्द्यं नास्ति, आनन्दं ददाति। आनन्दं ददाति। का आनन्दं ददाति? क्रीडा आनन्दं ददाति। शक्तिम् अपि ददाति। किं ददाति? शक्तिम् अपि ददाति। शक्तिं ददाति। का शक्तिं ददाति? क्रीडा शक्तिं ददाति। अनुशासनं बोधयति। किं बोधयति? अनुशासनं बोधयति। किम् अनुशासनं बोधयति? क्रीडा अनुशासनं बोधयति। परस्परमैत्रीं वर्धयति। कां वर्धयति? परस्परमैत्रीं वर्धयति। गृहे वयं पाठान् पठामः। कान् पठामः? गृहे वयं पाठान् पठामः। वयं कुत्र पाठान् पठामः? गृहे वयं पाठान् पठामः। प्रश्नानाम् उत्तराणि लिखामः। कानि लिखामः? उत्तराणि लिखामः। केषाम् उत्तराणि लिखामः? प्रश्नानाम् उत्तराणि लिखामः। श्लोकान् कण्ठस्थीकुर्मः। किं कुर्मः? श्लोकान् कण्ठस्थीकुर्मः। कान् कण्ठस्थीकुर्मः? श्लोकान् कण्ठस्थीकुर्मः। ततः स्वज्ञानं वर्धयामः। किं वर्धयामः? स्वज्ञानं वर्धयामः। स्वज्ञानं वर्धयामः। कुतः स्वज्ञानं वर्धयामः? श्लोकात् अथवा श्लोकेभ्यः स्वज्ञानं वर्धयामः। वयं उत्तमाः छात्राः भविष्यामः। वयं कीदृशाः छात्राः भविष्यामः? वयम् उत्तमाः छात्राः भविष्यामः। वयम् उत्तमाः छात्राः भविष्यामः। अत्र कुत्रापि सन्देहः अस्ति वा? न महोदय। सन्देहः नास्ति। सर्वम् अवगतम्? सन्देहः नास्ति खलु? नास्ति। अस्तु, तर्हि इदानीं भवन्तः वदिष्यन्ति कुत्र कुत्र द्वितीया विभक्तेः प्रयोगः अस्ति। एषः अस्माकं विद्यालयः। अत्र द्वितीया विभक्तेः पाठः अस्ति वा? द्वितीया विभक्तिरस्ति वा कुत्रापि? नास्ति। अस्माकं एषः इत्यत्र प्रथमा विभक्तिरस्ति।
अस्माकम् इत्यत्र षष्ठी विभक्तिरस्ति, विद्यालयः इत्यत्र प्रथमा विभक्तिरस्ति, तत्र प्रथमा विभक्ति प्रथमा विभक्तिः अस्ति। अस्माकं विद्यालयः विशालः अस्ति। अस्माकम् इत्यत्र का विभक्तिरस्ति? षष्ठी विभक्तिः अस्ति। षष्ठी विभक्ति विद्यालयः इत्यत्र का विभक्तिरस्ति? प्रथमा विभक्ति प्रथमः अस्ति। विशालः इत्यत्र का विभक्तिः अस्ति? तत्रापि प्रथमा विभक्तिः अस्ति। अस्ति इति किमस्ति? क्रियापदम् अस्ति। अस्ति इति किम्? क्रियापदम्। अत्र 500 छात्राः पठन्ति। अत्र इति किम्? अव्ययपदम्। अव्ययपदम्। 500 छात्राः पठन्ति। 500 इत्यत्र का विभक्तिः? प्रथमा विभक्तिः। का विभक्तिः? प्रथमा के पठन्ति? छात्राः पठन्ति। छात्राः पठन्ति। कति छात्राः पठन्ति? 500 छात्राः पठन्ति। छात्राः इत्यत्र का विभक्तिरस्ति? प्रथमा प्रथमः विभक्तिः अस्ति। किं वचनमस्ति? बहुवचनमस्ति। बहुवचनमस्ति। विद्यालयस्य भवनं सुन्दरम्। विद्यालयस्य इत्यत्र का विभक्तिः? षष्ठी विभक्तिः अस्ति। भवनम् इत्यत्र प्रथमा विभक्तिः का अस्ति। विभक्तिः? प्रथमा विभक्तिः। प्रथमः विभक्तिः प्रथमा अस्ति। विभक्ति। सुन्दरम् इत्यत्र का विभक्तिः? प्रथमः विभक्तिः अस्ति। प्रथमा विभक्तिः अस्ति। विद्यालयः पर्वतस्य उपरि अस्ति। विद्यालयः इत्यत्र का विभक्तिः? पर्वतस्य इत्यत्र का विभक्तिः? षष्ठी विभक्तिः अस्ति। उपरि इत्यत्र किमस्ति? अव्ययपदम्। उपरि इति अव्ययपदम्। अस्ति इति क्रियापदम्। क्रियापदम्। विद्यालयस्य वामतः उद्यानमस्ति। विद्यालयस्य इत्यत्र का विभक्तिः? षष्ठी विभक्तिः अस्ति। वामतः इत्यत्र का विभक्तिः? पंचमी विभक्तिः अस्ति। वामतः इति अव्ययम् अस्ति। वामतः इति किमस्ति? अव्ययम्। अव्ययम् अस्ति। यस्य शब्दस्य अर्थान् न जानन्ति वा शब्दस्य परिचयं न जानन्ति तं शब्दं भवन्तः लिखन्तु, स्वपुस्तिकायां लिखन्तु। अवगतवन्तः? आं महोदय। যে শব্দের অর্থ জানো না বা শব্দের পরিচয় জানো না সেটাকে নিজেদের খাতায় লিখে নাও। দক্ষিণতः अपि उद्यानम् अस्ति। किम् अस्ति? उद्यानम् अस्ति। उद्यानम् अस्ति। दक्षिणतः इत्यत्र का विभक्तिः? दक्षिणतः इति अव्ययं पदम् अस्ति। अपि इति अव्ययपदम्। अव्ययपदम्। उद्यानं प्रथमा विभक्तिः अस्ति। प्रथमा विभक्तिः अस्ति। अस्ति इति क्रियापदम्। क्रियापदम् अस्ति। विद्यालयस्य पुरतः ध्वजस्तम्भः अस्ति। विद्यालयस्य इत्यत्र का विभक्तिः? षष्ठी षष्ठी विभक्ति। पुरतः अव्ययपदम्। ध्वजस्तम्भः प्रथमः विभक्तिः अस्ति। क्रियापदम्। विद्यालयस्य पृष्ठतः वृक्षाः सन्ति। विद्यालयस्य इत्यत्र षष्ठी विभक्तिः अस्ति। षष्ठी विभक्ति। पृष्ठतः अव्ययपदम्। वृक्षाः प्रथमा विभक्तिः अस्ति। किं वचनं? बहुवचनम्। सन्ति क्रियापदम्। किं वचनं? बहुवचनम्। बहुवचनं।
एषा अस्माकम् अध्यापिका रमा। एषा इत्यत्र का विभक्तिः? प्रथमा विभक्तिः अस्ति। अस्माकम् अस्माकं षष्ठी विभक्तिः अस्ति। अध्यापिका प्रथमा विभक्तिः अस्ति। रमा प्रथमा विभक्तिः अस्ति। एषा अस्मान् संस्कृतं पाठयति। एषा इत्यत्र का विभक्तिः? एषा प्रथमा विभक्तिः अस्ति। प्रथमा विभक्तिः का विभक्तिः? एषा प्रथमा का विभक्तिः अस्ति। अस्मान् प्रथमा विभक्तिः अस्ति। द्वितीया विभक्तिः अस्ति। अस्मिन् पाठे प्रथमां द्वितीया विभक्तिरागता। प्रथमा द्वितीया विभक्तिः आगता। आदौ अस्मान् इत्यत्र का विभक्तिः? अहम् आवां वयं माम् आवाम् अस्मान्। स्मरन्ति वा? किञ्चित् पूर्वमेव वयं ज्ञातवन्तः खलु। अहम् आवां वयं माम् आवाम् अस्मान्। तर्हि अस्मान् इत्यत्र का विभक्तिः? द्वितीया विभक्तिः अस्ति। किं वचनं? बहुवचनं। संस्कृतम् इत्यत्र का विभक्तिः? द्वितीया विभक्तिः अस्ति। द्वितीय किं वचनं? एकवचनं। पाठयति क्रियापदम् इति क्रियापदम्। किं वचनम्? एकवचनं। किं वचनम्? एकवचनम्। एकवचनं। कथां इत्यत्र प्रथमा का विभक्तिः अस्ति। कथाम् इत्यत्र द्वितीया विभक्तिः अस्ति। द्वितीया विभक्तिः खलु। सा कथां श्रावयति। श्रावयति इत्यत्र किमस्ति? क्रियापदम्। श्रावयति इति क्रियापदम्। पाठ्योपकरणानि दर्शयति। पाठ्योपकरणानि दर्शयति। पाठ्योपकरणानि इत्यत्र का विभक्तिः? द्वितीया विभक्तिः अस्ति। द्वितीया विभक्तिः अस्ति। रूपाणि वदन्तु। उपकरणं पाठ्योपकरणौ। पाठ्योपकरणं पाठ्योपकरणे पाठ्योपकरणानि। पाठ्योपकरणं पाठ्योपकरणे पाठ्योपकरणानि। स्मरन्ति खलु। सुभाषितानि वाचयति। सुभाषितानि इत्यत्र का विभक्तिः? प्रथमा विभक्ति। द्वितीया विभक्ति। कानि वाचयति? सुभाषितानि वाचयति। सुभाषितानि रूपाणि कथं? द्वितीयायां सुभाषितं सुभाषितानि शीते सुभाषितानि। सुभाषितं सुभाषिते सुभाषितानि। गीतानि अपि गायति। गीतानि इत्यत्र का विभक्तिः? द्वितीया विभक्तिः अस्ति। द्वितीया विभक्तिरस्ति। गायति इति किं पदम्? क्रियापदम्। अपि इति अव्ययपदम्। सम्भाषणम् अपि बोधयति। सम्भाषणम् इत्यत्र का विभक्तिः? द्वितीया विभक्तिः अस्ति। द्वितीया विभक्ति। रूपाणि? सम्भाषणं
संभाषणे संभाषणानि हम्म, अस्माकं गणिताध्यापकः उत्तमतया गणितं बोधयति। इत्यत्र द्वितीया विभक्ति कुत्र अस्ति? गणितं गणितं। सः उत्तरकथनार्थम् अस्मान् प्रेरयति। इत्यत्र द्वितीया विभक्ति कुत्र अस्ति? अस्मान् अस्मान्। अस्मान् इत्यस्य द्वितीया विभक्तौ एकवचने किं रूपम्? माम् माम्। प्रथमा विभक्तौ द्विवचने किं रूपम्? आवाम् आवाम् रूपम् आवाम्। विनोदगणिकाः उक्त्वा सर्वान् हासयति। विनोदगणिकाः इत्यत्र का विभक्ति? प्रथमा विभक्ति द्वितीया विभक्ति। का विभक्ति? द्वितीया विभक्ति द्वितीया विभक्ति। रूपाणि कानि? रूपाणि विनोदकणिका विनोदकणिके विनोदकणिकाः सर्वे वदन्तु विनोदगणिकां विनोदगणिकं विनोदगणिके विनोदगणिकाः विनोदगणिकां विनोदगणिके विनोदगणिकाः। स्मरन्ति? सर्वान् हासयति। सर्वान् इत्यत्र का विभक्ति? द्वितीया विभक्ति द्वितीया विभक्ति। किं वचनं? बहुवचनं बहुवचनं। द्वितीया विभक्तौ द्विवचने किं रूपम्? सर्वे न सर्वो सर्वौ। आम् सर्वौ। विनोदगणिकाः उक्त्वा सर्वान् हासयति। हासयति इति किं पदम्? क्रियापदम् क्रियापदम्। वयं विद्यालयारम्भसमये प्रार्थनाश्लोकान् वदामः। वयम् इत्यत्र प्रथमा विभक्ति किमस्ति? किं वचनं? बहुवचनं वचनम्। अतः वयं वदामः। पश्यति वयं वदामः। अहं यदि अहं वदामि। आवां वदामः वदावः। आवां वदावः। त्वं वदसि वदसि। युवां वदथः वदथः। यूयं वदथ वदथ। प्रार्थना श्लोकान् इत्यत्र किमस्ति? का विभक्ति? द्वितीया विभक्ति अस्ति प्रथमायां रूपाणि कानि? श्लोकाः प्रथमा विभक्तौ रूपाणि। प्रार्थनाश्लोकः प्रथमा विभक्तौ सम्पूर्णम्। प्रार्थनाश्लोकाः प्रार्थनाश्लोकः प्रार्थनाश्लोकौ प्रार्थनाश्लोकाः। द्वितीयायां प्रार्थनाश्लोकं प्रार्थनाश्लोकं श्लोकौ प्रार्थनाश्लोकान्। शृण्वन्ति खलु? अद्य मम शब्दस्य कर्तनं न भवति खलु? न महोदय, शब्दस्य कर्तनं न भवति अद्य। स्पष्टं शृण्वन्ति? आम्। ভালোই হয়েছে।
নইলে কয়েকদিন ধরে যা হচ্ছিল আর থাকলে ইয়ে হয়। প্রত্যেকদিন এই সন্ধ্যেবেলাটায় না টাওয়ার চলে যায়, কেন আমি বুঝতে পারি না। খুব এটা কি জানি সমস্যা। তখন তো আরো খুব ভালো হয়, যখন ওদের সঙ্গে আমি কথা বলি বা গল্প করি তখন টাওয়ার ঠিক থাকে। যেই আমি পড়াটা শুরু করাতে যাব আবার ওরা শুনতে পারে না, টাওয়ার ডিস্টার্ব করে। এটা কেন? মিডিয়াম মাঝে মাঝে পড়াশোনা করতে চায় না, ওর ওই প্রবলেমটা খুব আছে। ও ভাবে মাঝে মাঝে আমাকেও ছুটি দাও। যাচ্ছে। इदानीं शब्दस्य कर्तनं भवति। इदानीं शब्दस्य कर्तनं भवति। इदानीं न। इदानीं नास्ति। नास्ति। स्पष्टं श्रूयते इदानीं? आम्। दीपान्वितादि दीपान्विता नेटवर्क হচ্ছে নাকি তোমার? দীপান্বিতাদি শুনতে পাচ্ছ? হ্যালো। তোমার লেফট হচ্ছ ক্রিয়াতে সম্যক। सही किमस्ति? मध्याह्ने न स्वकक्षां गच्छामः। कुत्र गच्छामः? स्वकक्षां गच्छामः। कुत्र गच्छामः? स्वकक्षां गच्छामः। के स्वकक्षां गच्छन्ति? के स्वकक्षां गच्छन्ति? वयं स्वकक्षां गच्छामः। वयं स्वकक्षां गच्छामः। स्वकक्षा इत्यत्र का विभक्तिरस्ति? स्वकक्षाम् इत्यत्र का विभक्ति? द्वितीया विभक्तौ बहुवचने किं रूपम्? स्वकक्षाः। स्वकक्षाः। संशोधनम्। सायं 5:00 वयं पाठान् पठामः। पाठान् इत्यत्र किं वचनं? बहुवचनम्। अविभक्तिः। द्वितीया विभक्ति। प्रथमा विभक्तौ द्विवचने किं रूपम्? पाठाः। प्रथमा विभक्तौ द्विवचने द्विवचने पाठौ। भो माने भोजनविषये पाथेयं स्वीकुर्मः। पाथेयः इति रूपम्। पाथेयम् इत्यत्र का विभक्तिः? द्वितीया विभक्तिः अस्ति। पाथेयम् इत्यत्र द्वितीया विभक्तिः भवति। एकवचनम्। द्वितीया विभक्तौ बहुवचने किं रूपम्?
अथेयानि तो द्वितीया विभक्ति पाथेयः शब्द पाथेयः पाथेयौ पाथेयाः पाथेयं पाथेयौ पाथेयान् वयं क्रीडामः सायं वयं क्रीडामः इत्यत्र द्वितीया विभक्ति कुत्र अस्ति? शब्दस्य कर्तनं भवति महोदय। स्पष्टं न शृणोमि। इदानीं শোনা যাচ্ছে? आम् इदानीं श्रूयते स्पष्टम्। सम्यक्। वयं सायं वयं क्रीडामः। आम् सायं वयं क्रीडामः। तो इत्यत्र किम् अस्ति? सायं इत्यत्र अव्ययपदम् अस्ति। वयं बहुवचनम् अस्ति। प्रथमा विभक्ति सायं वयं क्रीडामः इत्यत्र क्रियापदम् अस्ति। क्रियापदमस्ति उत्तमपुरुषे बहुवचनं खलु। द्वितीया विभक्ति कुत्रापि अस्ति? द्वितीया विभक्ति कुत्रापि नास्ति। कुत्रापि नास्ति। क्रीडा आनन्दं ददाति। क्रीडा किं ददाति? आनन्दं ददाति। आनन्दः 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 आनन्दौ आनन्दाः आनन्दं आनन्दौ आनन्दान् शक्तिम् अपि ददाति। किं ददाति? शक्तिम् अपि ददाति। शक्तिम् इत्यत्र का विभक्तिः? द्वितीया विभक्ति। द्वितीया विभक्ति। द्वितीया विभक्ति। एतं शब्दं वयं न पठितवन्तः। शक्ति शब्दं जानन्ति वा? पुनः वदतु महोदय। शक्ति शब्दं जानन्ति? शक्ति मोती शब्दं जानन्ति? आम् महोदय। मोतीवत् शक्ति भवति। मति मति मतया मतिं मति मतिं मत्या मतिभ्यां मतिभिः। तर्हि शक्तिम् इत्यत्र द्वितीया विभक्तौ रूपाणि शक्तिं मतिं शक्तिं शक्ति शक्तयः मतिं मति मतिं शक्तिः अनुशासनं बोधयति। अनुशासनम् अनुशासनम् इत्यत्र का विभक्ति? अनुशासनम् इत्यत्र द्वितीया विभक्तिः अस्ति। द्वितीया विभक्तिरस्ति। अनुशासनं रूपाणि द्वितीया विभक्तौ द्विवचने किं भवति? किमपि न श्रूयते। अनुशासनम् इत्यत्र द्वितीया विभक्तौ द्विवचने किं रूपम्? श्रूयते वा? श्रूयते वा? अनुशासनाः। अनुशासने अनुशासनम् अनुशासने अनुशासनानि अनुशासने अनुशासनानि अवगच्छन्ति? अनुशासनम् इति पुल्लिङ्गे अस्ति। नपुंसकलिङ्गे अथवा स्त्रीलिङ्गे शृण्वन्ति?
परस्परमैत्री वर्धयति कां वर्धयति परस्परमैत्रीं मैत्रीं वर्धयति परस्परमैत्रीं बहुवचने किं रूप परमैत्रीं पारस्परमैत्रौ पारस्परमैत्रीः परस्पर न परस्पर परस्परमैत्रीं परस्परमैत्र्यौ परस्परमैत्रीः सम्यक् शोभनम् गृहे वयं पाठान् पठामः कान् पठामः पाठान् इत्यादौ द्वितीया विभक्ति कुत्र अस्ति द्वितीया विभक्ति कुत्र अस्ति पाठान् प्रश्नानाम् उत्तराणि लिखामः द्वितीया विभक्ति कुत्र अस्ति उत्तराणि श्लोकान् कंठस्थीकुर्मः कुत्र अस्ति द्वितीया विभक्ति श्लोकान् अतः स्वज्ञानं वर्धयामः कुत्र अस्ति द्वितीया विभक्ति स्वज्ञानं वयम् उत्तमाः छात्राः भविष्यामः कुत्र अस्ति द्वितीया विभक्ति द्वितीया विभक्ति नास्ति अत्र द्वितीया विभक्तिर्नास्ति तर्हि पाठम् अवगतवन्तः भवन्तः अवगच्छामि सम्यक् अस्ति भवति आम् वर्गं कृत्वा लाभः भवति वा न श्रूयते न श्रूयते वा इदानीं स्क्रीन् श्रूयते दृश्यते स्क्रीन् दृश्यते आम् दृश्यते किं लिखितमस्ति तृतीया विभक्ति तृतीया विभक्ति उपरि किं लिखितमस्ति उपरि मध्यस्तरीय संस्कृत संभाषणवर्गे भवतां समेषां स्वागतं सर्वेषां भवति न वा? सर्वेषाम् इत्यपि भवति समेषाम् इत्यपि भवति समेषां शब्दस्य अर्थः किम् ये समेषां नाम सर्वेषाम् इत्येव इदानीं किमपि दृश्यते इदानीम् एकवर्णं दृश्यते किं दृश्यते बालकः दृश्यते बालकः अस्ति कः अस्ति बालकः अस्ति बालकः अस्ति हस्तः अस्ति कः अस्ति बालकः अस्ति हस्तः अस्ति कः अस्ति हस्तः अस्ति बालकः लिखति बालकः किं करोति बालकः लिखति बालकः हस्तेन लिखति बालकः हस्तेन लिखति बालकः केन लिखति बालकः हस्तेन लिखति बालकः हस्तेन लिखति बालकः हस्तेन किं करोति बालकः हस्तेन लिखति बालकः हस्तेन लिखति दण्डः अस्ति कः अस्ति दण्डः अस्ति दण्डः अस्ति आरक्षकः अस्ति कः अस्ति आरक्षकः अस्ति दण्डः अस्ति आरक्षकः अस्ति आरक्षकः दण्डेन ताडयति आरक्षकः
दण्डेन दण्डेन ताडयति। ताडयति। आरक्षकः केन ताडयति? दण्डेन ताडयति। आरक्षकः दण्डेन ताडयति। आरक्षकः दण्डेन ताडयति। आरक्षकः केन ताडयति? दण्डेन ताडयति। आरक्षकः दण्डेन ताडयति। इदानीं किमपि दृश्यते? दृश्यते? अश्वः अश्वः कः अस्ति? अश्वः अश्वः अस्ति। अश्वः अस्ति। बालिका अस्ति। का अस्ति? बालिका अस्ति। बालिका अश्वेन गच्छति। बालिका केन गच्छति? बालिका अश्वेन गच्छति। बालिका केन गच्छति? बालिका गच्छति। बालिका केन गच्छति? बालिका बालिका अश्वेन गच्छति। तर्हि किं जातं? हस्तः दण्डः हस्तः अश्वः हस्तेन दण्डः दण्डेन बालकः हस्तेन लिखति। बालकेन। सिंहः सिंहेन। वानरः वानरेण। दण्डेन। शुकः शुकेन भल्लूकः भल्लुकेन। चन्द्रः चन्द्रेण। वृद्धेन वृद्धः। मकरः मकरेण। मयूरः मयूरेण। हस्तः अस्ति। हस्तः अस्ति। कौस्तः युवकः ताडयति। युवकः किं करोति? ताडयति। युवकः हस्ताभ्यां ताडयति। युवकः हस्ताभ्यां ताडयति। युवकः काभ्यां ताडयति? युवकः युवकः हस्ताभ्यां ताडयति। युवकः हस्ताभ्यां युवकं ताडयति। युवकः हस्ताभ्यां कं ताडयति? युवकः युवकं ताडयति। दण्डः अस्ति। कौस्तः
आरक्षकः अस्ति, आरक्षकः अस्ति, आरक्षकौ स्तः, कौ स्तः, आरक्षकौ स्तः, आरक्षकौ दण्डाभ्यां ताडयतः, आरक्षकौ काभ्यां ताडयतः, आरक्षको दण्डाभ्यां ताडयतः आरक्षकौ दण्डाभ्यां ताडयतः, कौ दण्डाभ्यां ताडयतः, आरक्षको दण्डाभ्यां ताडयतः आरक्षकौ दण्डाभ्यां नरौ ताडयतः। अत्र एकः नरः अस्ति, अत्र एकः नरौ, आरक्षकौ दण्डाभ्यां नरौ ताडयतः। नरौ इत्यत्र का विभक्तिरस्ति? प्रथमा द्वितीया विभक्तिरस्ति। का विभक्ति? द्वितीया विभक्ति अस्ति। आरक्षकौ इत्यत्र का विभक्तिः? प्रथमा विभक्तिः अस्ति प्रथम दण्डाभ्याम् इत्यत्र का विभक्तिः? तृतीया विभक्तिः अस्ति तृतीया विभक्तिः अस्ति। ताडयतः तत्र क्रियापदम् ताडयतः किं वचनं? द्विवचनम् अश्वः अस्ति, अश्वः अस्ति, अश्वौ कौ स्तः, अश्वौ स्तः अश्वौ स्तः, कौ स्तः, अश्वौ स्तः अश्वौ स्तः। बालिका अस्ति, बालिका अस्ति, बालिके स्तः, के स्तः, बालिके स्तः बालिके स्तः, बालिके अश्वाभ्यां गच्छतः, बालिके अश्वाभ्यां गच्छतः, बालिके अभ्यां गच्छतः, बालिके अश्वाभ्यां गच्छतः अश्वन अश्वा अश्वाभ्यां गच्छतः, काभ्यां गच्छतः, अश्वाभ्यां गच्छतः अश्वाभ्यां गच्छतः। हस्तः हस्तेन हस्ताभ्यां, बालकः बालकेन बालकाभ्यां, दण्डः दण्डेन दण्डाभ्यां, अश्वः अश्वेन। हरि ओं शृण्वन्ति? हरि ओं শুনতে পাচ্ছ? শ্রীয়তে হলো? তর্हि वदन्तु। तरुणः तरुणेन तरुणाभ्यां, घटः घटेन घटेन घटाभ्यां, मकरः मकरेण मकराभ्यां मकराभ्यां मर्कटः मर्कटेन मर्कटाभ्यां मकरः नाम कः? कुमिर कुमिर। मर्कटः कुमिर मर्कटः
मकरः मर्कटः मर्कटः कः वानरः मर्कटः कः वानर मकरः कुमीर कुमीर अवगच्छन्ति आम् कुक्कुरेण कुक्कुराभ्यां कुक्कुराभ्यां मूषकः कुक्कुराभ्यां मूषकेन मूषकाभ्यां मूषकाभ्यां बिडालः बिडालेन बिडालाभ्यां बिडालस्य मार्जारः खलु बिडालः इत्यपि नाम मूषकः मूषकेन मूषकाभ्याम् हस्तः अस्ति हस्तः अस्ति हस्तः अस्ति हस्तः अस्ति हस्ताः सन्ति केसि हस्ताः सन्ति हस्ताः सन्ति बालकः अस्ति बालकः अस्ति बालकाः सन्ति के सन्ति बालकाः सन्ति बालकाः सन्ति भवत्यः विद्यालये एवं भोजनं कृतवत्यः तस्मिन् समये न नासीत् भवति भवता स्म नासीत् न भवति स्म भवत्सु अन्या कापि भवति नास्ति वा प्राथमिकविद्यालये पावरुटी शब्दस्य संस्कृत किम् पावरुटी शब्दस्य संस्कृतशब्दः किं भवति रोटिका रोटिका प्राथमिकविद्यालये रोटिका ददाति स्म तर्हि बालकाः हस्तैः खादन्ति बालकाः खादन्ति बालकाः हस्तैः खादन्ति हस्तैः खादन्ति दण्डः अस्ति दण्डः अस्ति दण्डः अस्ति दण्डः अस्ति दण्डाः सन्ति के सन्ति दण्डाः सन्ति दण्डाः सन्ति आरक्षकः अस्ति आरक्षकः अस्ति आरक्षकः अस्ति आरक्षकः अस्ति आरक्षकः अस्ति आरक्षकाः सन्ति के सन्ति आरक्षकाः सन्ति आरक्षकाः सन्ति आरक्षकाः दण्डैः ताडयन्ति आरक्षकाः कैः ताडयन्ति आरक्षकः दण्डैः ताडयन्ति आरक्षकाः कैः ताडयन्ति आरक्षकाः कैः ताडयन्ति आरक्षकः दण्डैः ताडयन्ति आरक्षकाः दण्डैः ताडयन्ति अश्वः अस्ति अश्वः अस्ति अश्वः अस्ति अश्वाः सन्ति के सन्ति अश्वाः सन्ति अश्वाः सन्ति नराः अश्वैः गच्छन्ति नराः अश्वैः गच्छन्ति
नराः कैः गच्छन्ति नराः अश्वैः गच्छन्ति नराः अश्वैः गच्छन्ति नराः कैः गच्छन्ति अश्वैः गच्छन्ति नराः कैः गच्छन्ति अश्वैः नराः अश्वैः गच्छन्ति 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 त्रि हस्तः हस्तेन हस्ताभ्यां हस्तैः दण्डः दण्डेन दण्डाभ्यां दण्डैः अश्वेन वस्तु अश्वेन अश्वाभ्यां अश्वाभ्याम् अश्वैः दण्डदीपेन दण्डदीपाभ्यां दण्डदीपैः बालकेन बालकाभ्यां हरि ओम् आम् स्पष्टरूपेण न श्रूयते न श्रूयते इदानीं श्रूयते श्रूयते खलु आम् तर्हि कुक्कुरेण कुक्कुराभ्यां कुक्कुरैः कुक्कुराभ्यां कुक्कुरैः शृण्वन्ति खलु घटिकाभ्यां घटैः गजेन गजेन गजाभ्यां गजैः तरुणेन तरुणेन तरुणाभ्यां तरुणैः तरुणेन तरुणाभ्यां तरुणैः नृपेण नृपेण श्रूयते महोदय हरि ओम् इदानीं न श्रूयते हरि ओम् श्रूयते हरि ओम् इदानीं श्रूयते हरि ओम् श्रूयते परन्तु स्पष्टरूपेण न श्रूयते स्पष्टं नास्ति इदानीं श्रूयते महोदय इदानीं श्रूयते आम् श्रूयते अस्ति वा भवन्तः बोरिङ्ग् भवन्ति वा किम् भवन्ति बोरिङ्ग् कृत्वा सम्यक् न श्रूयते महोदय
শ্রীয়তে শ্রুয়াতে। যখন বলো তোমাদের কি কি সমস্যা বা কিছু সাজেশন পড়ানোতে, যে আপনি এইভাবে করুন বা এটা করুন, দিলে আমাদের লাভ হবে, এরকম তোমরা বলতে পারো নিঃসন্দেহে। বলো তোমাদের কিছু সমস্যা হচ্ছে পড়াতে বা কিছু অসুবিধে, নাকি যেমন যাচ্ছি সেটা ঠিকই যাচ্ছি। বলো তোমাদের কি কিছু সমস্যা থাকলে বলো আমাকে। আর 3 মিনিট টাইম আছে, বলো সকলে। समस्या नास्ति। সমস্যা নাস্তি। नास्ति। যেভাবে পড়া চলছে ওইভাবে চলবে নাকি অন্য কিছু ভাবে করা যেতে পারে? স্যার বলছি যে বাড়িতে কিভাবে মানে উচ্চারণের প্র্যাকটিসটা কি করে করব, মানে বাড়িতে সেটাই একটু উচ্চারণের মানে বাড়িতে যে প্র্যাকটিস কিভাবে করবে? উচ্চারণের প্র্যাকটিস করতে শ্লোক উচ্চারণ নাকি মানে সংস্কৃত পড়তে গিয়ে যে উচ্চারণ? না, সংস্কৃত পড়া। পড়ার কাজ করতে পারো, বাংলা টানটা তো থেকেই যাচ্ছে। আচ্ছা, ওই ক্ষেত্রে আমরা একটু করতে পারি। একটা হচ্ছে কি, আমি তোমাদের যা বিভক্তি পড়াবো এবার থেকে, বিভক্তি সম্বন্ধে আরেকটা করে গল্প আমরা প্রত্যেক ক্লাসে দেখবো। ঠিক আছে, আজকে যেভাবে আমি একটা তৃতীয় বিভক্তির একটা পাঠ পড়লাম, ঠিক আছে, তারপরে ওটা তো আমাদের চলবে। আজকে যে পাঠটা ছিল ওটা ঠিক ছিল নাকি কোনো আরো কিছু দরকার? না, প্রথম দিকে ঠিকই আছে। তো তোমরা কাজ করতে পারো, বাড়িতে পড়ার অভ্যাসের জন্য তোমরা একটা গল্পের বই কিছু পড়িয়ে, ঠিক আছে, আমাকে ধরো তোমরা ছবি পাঠিয়ে দিলে, ঠিক আছে, তুমি ওই গল্পটা পাঠ করলে, দিয়ে আমাকে একটা রেকর্ডিং পাঠিয়ে দিলে, গ্রুপে পাঠাতে পারো, ঠিক আছে। তো গ্রুপে পাঠালে অথবা আমাকে পার্সোনাল মেসেজও করতে পারো যে স্যার আপনি এটা একটু শুনে নিন, ঠিক আছে। তো আমি শুনে নিতে পারি, অথবা গ্রুপেও দিতে পারো, যে কোনো এতে দিলে যে স্যার আমি গল্পটা পড়েছি, যদি কারোর গ্রুপে দিতে অসুবিধা হয় সে আমাকে তোমার ফোনেও পাঠাতে পারে। কিন্তু যে পড়লে যে স্যার আমি এটা পড়েছি, নিলে আমি হয়তো ওটা জিনিসটা আমি একটু শুনে নিলাম, দিলে আমি বলে দেবো যে এটার এই উচ্চারণ করো বা ওটার ওই উচ্চারণ করো, দিলে হয়ে যাবে। আর একটা কথা যেটা হচ্ছে কি, তোমরা প্রত্যেক দিন সকালবেলা থেকে রাত্রিবেলা পর্যন্ত অন্তত 2 থেকে 4 বার প্রত্যেক বর্ণমালা অ থেকে একদম হ পর্যন্ত বর্ণমালাটাকে জাস্ট একবার উচ্চারণ করবে। যেমন ধরো আমি বলছি, শোনো, অ, আ, ই, ই, উ, উ, রি, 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 এ, ऐ, ओ, औ, क, ख, ग, घ, ङ, च, छ, ज, झ, ञ, ट, ठ, ड, ढ, ण, त, थ, द, ध, न, प, फ, ब, भ, म, य, र, ल, व, श, ष, स, ह। বলতে আমার 1 মিনিটও টাইম লাগেনি। তোমরা এইভাবে যদি প্রত্যেক দিন করতে থাকো, 2-4 বার 5 বার করলে উচ্চারণটা ঠিক হয়ে যাবে। বুঝতে পেরেছো? বলছি যে হ্যাঁ স্যার, হ্যাঁ বলছি যে এই সংস্কৃতে কথোপকথনটা আর একটু যদি বেশি হয়, বা সংস্কৃতে হয়তো আমরা 5 বা 10টা বাক্য একটু লিখলাম, যদি আপনি কারেকশন করে দেন, তাহলে গ্রামাটিক্যাল যে মিস্টেক গুলো সেগুলো এগুলো কি ঠিক হতে পারে। আমি মানে অবশ্যই করে দেব, লেখার ক্ষমতা আর বলার ক্ষমতাটা একটুখানি করতে চাই, কারণ এগুলোতে তো একদমই পারি না। হ্যাঁ, ওটা করতে করতে হয়ে যাবে। যেমন ধরো আমার এই ক্লাসটা পুরোটাই সংস্কৃততে হচ্ছে, তো এটাতে ওই অভ্যেসগুলো হতে হতে চলে আসে। অনেকগুলো শব্দ এটা কিভাবে বলবো, মানে এই শব্দটা কি হবে, এগুলো বলতে গেলে যে থেমে যাই আর কি, মানে বুঝতে পারি না যে এখানে অনেকগুলো শব্দ দিলে অনেক সময় কি হয়, আমাদের সংযোজক অব্যয় টব্যয় ইত্যাদি যেমন বাংলাতে থাকে না,
সেই রূপ কিছু সংস্কৃতিতেও থাকে। সেই সমস্ত জিনিসগুলো যেমন ধরো আমি বাড়ি গেলাম, খেলাম, ঠিক আছে, আমরা তো বাংলাতে এরকম বলি না, আমরা বলি বাংলা বাড়ি গিয়ে খেলাম, বুঝলি তো? তো বাড়ি গিয়ে খেলাম মানে এখানে দুটো আছে, বাড়ি গেলাম আমি ভাত খেলাম, ঠিক আছে। তো এখানে সংযোজক একটা অব্যয়, অহং গৃহম গত্বা অন্নম খাদিতবান, ঠিক আছে। তো এই যে গত্বা ইত্যাদি যে সমস্ত সংযোজক অব্যয় যেগুলো আছে, ব্যাকরণগত দিক থেকে যে সমস্ত প্রয়োগগুলো আছে, ওইগুলো তোমাদের যে ব্যাকরণ ক্লাসগুলো হচ্ছে ওগুলোর থেকে যদি তোমরা মোটামুটি শিখে যাও তখন আর এখানে সমস্যাগুলো হবে না। বুঝা গেছে? হ্যালো, শোনা যাচ্ছে? হ্যাঁ স্যার। হুম। তো এইভাবে মানে সংস্কৃতে কিছু কিছু প্রয়োগ যদি আমরা মানে ব্যাকরণগত যে সমস্ত জিনিসগুলো আছে, যেগুলো আমাদের ব্যাকরণের ক্লাস হচ্ছে বা কিছু হচ্ছে, ওখানকার কি কিছু হোম টাস্ক দিচ্ছে না? হ্যাঁ হোম টাস্ক কি কিছু দিচ্ছে ওখানে? হ্যাঁ দিচ্ছেন। দিচ্ছে তো? আচ্ছা, তো আমি একটা জিনিস করতে পারি, আমার কাছে যদি কিছু গল্প আছে, ওই গল্পটাকে আর ওই গল্পের কিছু হোম টাস্ক আমি তোমাদের পাঠিয়ে দেবো গ্রুপে। হ্যাঁ ওই গল্পটাকে পড়ে ওই গল্পের যে প্রশ্নগুলো যেগুলো আছে ওগুলো তোমরা নিজেরা একটু সমাধান করতে পারো। ওর কাজ দেবো আমি, ছোট ছোট হ্যাঁ গল্প স্যার। তোমরা নিজেরা হ্যাঁ খুবই হ্যাঁ স্যার। কোনো অসুবিধা, তো আমি ওরূপ ভাবে একটা বইয়ের থেকে ধরো স্ক্যান করে আমি দিয়ে দিলাম, তো তোমরা ওটাকে প্র্যাকটিস করার চেষ্টা করো, সকলে সলভ করো। দিলে আমাকে পাঠিয়ে দিও, স্যার আমি হ্যাঁ। দেখি নেবো। ঠিক আছে, যে ওই গল্পটাই তোমরা একবার রিডিং পড়ে আমাকে শুনিয়ে দিলেও হবে, ঠিক আছে। হ্যাঁ হ্যাঁ দিলে তোমাদের পড়ার অভ্যেসটাও হয়ে যাবে, বলার এটাও হবে। হবে, বলাটাও হবে। আচ্ছা, বেশ, ঠিক আছে, এতটাই। सर्वेभ्यो नमो नमः, धन्यवादः। নমো নমঃ। নমস্কার সকলে, সকলে ভালো থাকবেন, সুস্থ থাকবেন। স্যার পরের আপনিও ভালো ক্লাসে আবার থাকবেন। দেখা হবে সামনের মঙ্গলবার। হ্যাঁ ঠিক আছে। আচ্ছা।